2005થી અમે શિવ મહિમ સ્તોત્ર દર શ્રાવણ મહિનામાં કરીએ છીએ. તો આજે અમે કન્ટિન્યુઝ એનું ગાન કરીશું. સૌરાષ્ટ્રે સોમનાથમ ચ શ્રીશૈલે મલ્લિકાર્જુન ઉજ્જૈન મહાકાલમ મલ્લેશ્વર પરલ્યામૃતનાથમ ચ ડાકિન્યા ભીમશંકર સેતુ વંદે રામેશમ નાગેશમ દારુકા વારાણસ્યાદિશ્વેશમ ધર્મકં ગૌતમીકટે હિમાલये તુ કેદારમ દુષ્મેશમ ચ શિવાલય एतानि ज्योतिर्लिङ्गानि शाय प्रातः पठे सप्तजन्म कृतं पापं स्मरणेन श्री गणेशाय पुष्पदन्तं पारन्ते परमविदुषोऽयत् सतसि श्रुतिब्रह्मादीनामपि तदवसन्नास्त्वयि तथा वाच सर्वस्वमतिपरिणामावधिगुणं ममापेश स्तोत्रे हरनिर्वाद परिकर अतीतपन्थानं तव च महिमा मनसय रततावृतायं चकितमपि तत्ते श्रुतितव्यं सकस्य स्तोत्रव्य कथितविघ्नकस्य विषय पदे तवाची मे पतति न मनकस्य न वच मधुस्थिता वाच परमं गम्भीरविदवतम् सव ब्रह्मं किं वा कपिसुरगुरोर्विस्मयपदं ममाद्वैतां वाणी गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तपैश्वर्ययत्न चतुर्दशरक्षा त्रयीव्यस्तुं व्यस्तं त्रिषु गुणभिन्नासु तनुषु अपव्यानामस्मिन् वरदरमणीयामरमणि विहन्तु व्याक्रोशि विगतदैके जडधियं किमिह किं काय सकलु किं पायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादानैति च अतः कश्चर्येकैरनरसदुस्तो वदति कृतकोऽयं कास्मिन् करयति मोहाय च तथा अजन्मानो लोका किमवयवयन्तोऽपि जगता अधिष्ठातारं किं पवविकीर्णादत्य भवति अनिशो वा कुर्यात् भुवनजननेकपरिकर यतो मन्दास्ताम्रजभवरसंसेरतैः त्रयी साङ्ख्यं योग पशुपतिं वैष्णवन्ति प्रवीणे प्रस्थाने परमिदपत्यमिति च रुचीनां वैति च ऋजुर्विगणानापततुषा नामेको गम्य त्वमसि वयसा मरणमैव ममोक्षखड्वाङ्गं परशुरचनं भस्मपणिनं कपालं चेदीय तव वरदतन्त्रोपकरणं सुरास्तां वृद्धि ददति भवन्तु प्रणितं न हि स्वात्मारामं विषयमृततृष्णा भ्रमयति त्वं कर्षि सर्व सकलममरस्वं दुर्विधम् द्रव्याद्रव्ये जगति गगति व्यस्तविषये समस्ते एतस्मिन् पुरमदनदैवी स्मृतैकं सुमञ्जिह्वे नीत्वा न करुणदृष्टामुकरता तवैश्वर्ययत्नाद्यदुपरिविरज्जीवरिगः परिचेतु यागा अनलमनलस्कन्दवपुषं ततो भक्तिश्रद्धा परगुरुनद्यागिरिशय स्वयं तस्तेताभ्यां तव किमनुवृत्ति न फलति अयत्नादापाद्य त्रिभुवनमवेद व्यतिकरं रसास्यो यत्बाहुं न भूतरणकण्डो परवसं शिरपद्मश्रेणी रचितचरणाम्बोर्भवै शिरायास्तद्भक्ते त्रिपुरहरविस्मूर्जितं अमुसत्सेवा समधिगतसारं भुजवनं कैलासेति वदति वसतोऽपि प्रमथम् अलव्याप्याकारे प्रलसलितापुष्टशिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मुह्यति खलम् यदत्रिसूत्राम्नो वरद परमोच्चैरपि सति अधश्चक्रे बाण परिजनविधेय त्रिभुवनं न तच्चित्रं तस्मिन् परिवसितरितचरणयो न कस्याप्युन्यन्ते भवति शिरस्वस्थैः न वदति अकाण्ड ब्रह्माण्ड क्षयचक्रदेवासुरकृपा
विधेयस्यासीद्य स्त्रीनयनमिसंसं गतवत सकलमासकण्ठे तव न कृतेन श्रियं विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिः असिद्धार्थानैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखः सपश्यन्नि सर्वा इतरसुखसाधारणमुखं स्मरस्मर्तव्यात्मा नहि वशिष्पथ्य परिभव महितादाधाता व्रजति सहसा संशयपदं पदं विष्णुभ्राम्य कुचपद्यलुभ्रागुणं मुहुर्योद्योयाद्यतटाटाडितटका जगद्रक्षायै त्वं नटसि ननु मामेव विपुला यद्व्यापीतारा गणकुन्दफेनोत्तमरुचि प्रवाहो वाराय सतलदुरष्टशिरसिते जगद्वीपाकारं चलति वलयं तेन कृतमिति मलिनेवोमेयं धृतमहिमदिव्यं तव वपु रथक्षोणीयन्ता सतदुतिरगेन्द्रो दण्डतु रथाङ्गे चन्द्राको रथचरणपाणि सरति दिदक्षोत्रे कोऽयं त्रिपुरतुणमाडम्बरविधि विधेये क्रीडन्यो न खलु परतन्त्रा प्रभुतिः हरिस्ते साहस्रं कमलबलिबाधाय पदयो यदेको नेतस्मिन् निजमुदरनेत्रकमलं ततो भक्त्युद्रेकपरिणतिमसौ च प्रवक्ष त्रयाणां रक्षायै त्रिपुरवरजागर्ति जगतां कृतौ सुप्ते जाग्रतमसि फलयोगे क्रतुमतं कपर्कप्रस्थं फलति पुरुषाराधनमुखि अतस्त्वं सम्प्रेक्ष्य क्रतुसुफलदानप्रतिभूतं सुतो सत्त्वा बद्ध्वा दृढपरिकरकर्मसुजनं तुर्यादक्षो दक्ष व्रतपतिरतिसस्तुलमन ऋषीणां पार्थिव्यं शरणदसदस्यासुरगणं क्रतुपेशस्तत्त्वं क्रतुफलविधानं व्यसनिनं ध्रुवं कर्तुं श्रद्धा विदुरमविचाराय युवका प्रजानाथं नाथ प्रसवं स्वां दुरितं ततं रोहिभूता रिरमयुषुपुष्यस्य वपुषा तनुस्पाणेयात दिवमपि सपत्रा प्रसन्तं तेजापि त्रजति दुर्गव्याधरसं स्वलावण्या संसा द्रुततनुसमन्माय नव पुरं दृष्ट्वं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रेणं देवी यमनिरतदेहार्तघटना तवैति कामत्वा पदवरदुरुद्धायुवतय श्मशाने स्वाक्रीडा स्मरहरवशाचा सहचरा चिताभस्मालेप स्रगपिनुकरोति परिकर अमङ्गल्यं शीलं तव भवतु नामेव मह्यं तथापि स्मर्तॄणा वरद परमं मङ्गलमसि मनः प्रत्यक्चित्ते सविगमवदायातमरुषु प्रपश्य द्रोमाण प्रमदसलिलोत्सं निकरश यदा लोक्यादागपदैव निमज्जामृतमये ततच्चत्सत्तत्त्वं किमपि यमिनस्तकिलभवन् तमाकस्त्वं सोम तमसि पवनस्त्वं हुतमः तमापस्त्वं व्योम त्वमुदर्णदात्मा त्वमिति च परिच्छिन्नामेव त्वयि परिणतापि प्रकृतिः नमेत्मस्तत्तत्त्वं वयं न तुर्यत्वं न भवति त्रयी श्रीस्तो वृत्ति स्त्रिभुवनमतो त्रीनभिसुर नकाराद्ये वर्णे स्त्रिभिरपि ददति न तुरीयं ते कामद्वरिभिरवरुन्दानमनु समस्तं व्यस्तं तां शरणदमुनाद्यो इति पदं भव सर्वो रुद्र पशुपतिरथोग्रसमः तथापि मेषाना इति यदविधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवशुभिरपि प्रियायास्मे काम्ने प्रणमितनमस्योऽस्मि भवति नमो नैतिष्ठाय प्रियतवदभिष्ठाय च नमो नमो क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमो नमो वसिष्ठाय त्रिनयनयशिष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः भवरजसे विश्वोपत्तो भवाय नमो नमः प्रवृतं से तत्संहारे हराय नमो नमः जनसुभक्ते सक्तो दृप्तो मुराय नमो नमः ब्रह्मसिमते मिश्रे गुरुणे शिवाय
वश्यं वचेदं कवचतुलसीमो लङ्घिनी कष्टदष्टि इति चट्टमहन्ति कृत्य मां भक्तिराधा वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितकी समस्या कज्जलं सिन्धुपात्रे सुहृदवर्षाकालेखनी पत्रं लिखते गृहीत्वां शारदां सर्वकालं ततगुणानां निष्पारं नयाति असुरसुरमुनीन्द्रे अर्चिते सेन्द्रमूले कृतदिगुणमयिनो निर्गुणसेवरस्तु सकलगुणवरिष्ठः पुष्पदन्ताभिधानो रुचिरबलदुर्ते स्तोत्रमेतच्चकारम् अहरणभद्यं रुचते स्तोत्रमेतत् पठति परमभक्त्यासुतचित्तोमानम् स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरजनमायुपुत्रवान् कीर्तिमाश्च महेशानापरो देवो महिम्नो नापरास्ति अघोरानां परो मन्त्रो नास्ति तत्त्वं पुरोपरम् दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकार्यं महिम्नस्तवपाठस्य कलानाहंसि चौरसिं कुसुमदसननाम सर्वगन्धर्वराजा शिशुसचतुर्मूले देवदेवस्य दासः सकलविजयमहिम्नो भ्रष्टैवासरोषास्तवनमिदं काशीदिव्यदिव्यमहिम्ना सुरवरविलोच्यं स्वर्गमोक्षैकहेतुं पठति मनुष्यं प्राञ्जलिं नान्यचेता रचति शिवसमीपं किन्नरे स्तूयमानस्तवनमिदमहं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभासितम् अनुपम्यं मनोहारि शिवमीश्वरमन्नम् इत्येषामयि पूजा श्रीवर्षं गर्वादय अर्पिता तेन देवेश प्रियतां मे सदा शिव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं विकालं वातिकालं यपठेन सर्वपापविमुक्तः शिवलोके पुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण कीर्तिशहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपति मनीषः समीशाननिर्वाणरूपं विभुव्यापकं ब्रह्म वेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजे निराकारमोङ्कारमूलं तुरीयं निराज्ञानगोतीतमीशं गिरीशं करालं महाकालकालं कृपालं गुणागारसंसारपारं नतोऽहं तुषाराद्रिसङ्काशगौरं गभीरं मनोभूतकोटिप्रभाश्रीशरीरं स्फुरन्मौलिकल्लोलिनीचारुगङ्गालसत्कालमाले दुःखण्ठे भुजङ्गाञ्चलत्कुण्डलं शुभनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालं मृगाधीशचर्माम्बरं कुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि प्रचण्डं प्रकृष्टं प्रगल्भं परेशम् अखण्डं गजं भानुकोटिप्रकाशं त्रयशूलनिर्मूलनं शूलपाणि भजेऽहं भवानी पतिभावकं कलातीतकल्याणकल्पान्तकारी सदा सज्जनानन्ददाता पुरारी चिदानन्दसन्देहमोहापहारी प्रसीद प्रसीद प्रभो मन्मतारी न यावत् पुमानाथ पादारविन्दं भजन्ति न लोके परे वा नारायणाः न तावत् सुखं शान्तिसन्तापनाश प्रसीद प्रभो सर्वभूतादिवासं न जानामि योगं जपं नैव पूजा नतोऽहं सदा सर्वदा सम्भुतुभ्यं जराजन्म दुःखोदतातप्यमानं प्रभो पाह्यापन्नमामीश शम्भो रुद्राष्टमिदमुक्तप्रेण हन्तोऽसि ये पठन्ति नराः तेषां सम्पूर्णसिद्धिः चरणे पड़ी मागू घड़िए घड़ी कष्ट भागो दया करी दर्शन शिव आपो तमे भक्तोना दुख हरनारा शुभ सौनु सदा करनारा હું તો મંદમતી તારી કડગતી
કષ્ટ કાપો. દયા કરી દર્શન શિવ આપો. આપો ભક્તિમાં ભાવ અનેરો, શિવ ભક્તિમાં ધર્મ ગણેરો. પ્રભુ તમે પૂજો, દેવી પાર્વતી પૂજો, કષ્ટ કાપો. દયા કરી દર્શન શિવ આપો. અંગે ભસ્મ સ્મશાનની ચોળી, સંગે રાખો સદા ભૂત ટોળી. ભાલે તિલક કરું, કંઠે વિષ ધરું, અમૃત આપો. દયા કરી દર્શન શિવ આપો. નીતિ નેતિ જ્યાં વેદ કહે છે, મારું ચિતડું ત્યાં શાબા ચાલે છે. સારા જગમાં છે તું વસુધારામાં, હું શક્તિ આપો. દયા કરી દર્શન શિવ આપો. હું તો એકલ પંથ પ્રવાસી, છતાં આત્મા કેમ ઉદાસી. થાક્યો મથીરે મથી, કારણ જડતું નથી, સમજણ આપો. દયા કરી દર્શન શિવ આપો. આપો દ્રષ્ટિમાં તેજ અનોખું, સારી સૃષ્ટિમાં શિવ રૂપ દેખું. મારા દિલમાં વસો, આવી હૈયે હસો, શાંતિ આપો. દયા કરી દર્શન શિવ આપો. ભોળા મહાદેવ ભવ દુઃખ કાપો, નિત્ય સેવાનું શુભ ફળ આપો. ટાળો માન મદ, ગાળો ગર્વ સદા, ભક્તિ આપો. દયા કરી દર્શન શિવ આપો. અંગે શોભે છે રુદ્રની માળા, કંઠે લટકે છે ભોરિંગ કાળા. તમે પુણ્યાપતિ, અમને આપો મતિ, કષ્ટ આપો. દયા કરી દર્શન શિવ આપો. શંભો શરણે પડી, માંગુ ઘડીએ ઘડી, કષ્ટ આપો. દયા કરી દર્શન શિવ આપો. त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्, उर्वारुकमिव बन्धनान्, मृत्योर्मोक्षीयमामृतात्. ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्, उर्वारुकमिव बन्धनात्, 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 मृत्योर्मोक्षीयमामृतात्. ॐ त्र्यम्बकं
पुष्टिवर्धनमुर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृता ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृता ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृता ॐ नमः पार्वतीपते